सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन तरुणः आचार्यम् उपसर्प्य अवदत्, अहं भवतः शिष्यः भवितुम् इच्छामि। आश्रमे स्थित्वा अध्ययनं कृत्वा अग्रे सन्न्यासं स्वीकर्तुम् इच्छामि इति। ये आश्रमं प्रवेष्टुम् इच्छेयुः तेषां योग्यतासामर्थ्याधिकं बहुधा परीक्षते स्म आचार्यः। अयं विषयः सर्वैः अपि ज्ञायते स्म। अयं तरुणः अपि एतं विषयं जानन् सर्वविधं सन्नाहं कृत्वा एव आगतवान् आसीत्। अतः गुरुणा आयोजितासु सर्वासु परीक्षासु सः उत्तीर्णः जातः। तथापि आचार्यः अवदत्, सप्ताहानन्तरम् आगम्यताम्, तदा अहं मम निर्णयं श्रावयिष्यामि इति। सः तरुणः ततः प्रतिगतः। अनन्तरदिने एव आचार्यः कश्चित् धनिकम् आश्रमभक्तम् आहूय तरुणस्य विवरणादिकं श्रावयित्वा, अयम् उन्नतस्थाने नियोजितव्यः, अधिकं वेतनम् अपि दातव्यम् इति असूचयत्। तदानुगुण्येन सः धनिकः तं तरुणम् आहूय सामान्यं परीक्षणं विधाय तम् उद्योगे नियुक्तवान्। अनिरीक्षितम् एतम् अवसरं प्राप्य सः तरुणः अपि सन्तुष्टः। अनन्तरदिने एव सः कार्यालयं प्रति गमनम् आरब्धवान्। सप्ताहानन्तरं तं तरुणम् आनाय्य आचार्यः अवदत्, त्वं सर्वासु परीक्षासु उत्तीर्णः असि, अतः तव शिष्यत्वम् अङ्गीकृतं मया। श्वः एव आश्रमम् आगन्तुम् अर्हसि इति। तदा तरुणः शिरः अवनमय्य अवदत्, शिष्यत्वम् ईष्ट्वा मया आश्रमं प्रति आगतम् इति तु सत्यं, किन्तु अत्रान्तरे मया उत्तमः उद्योगः प्राप्तः, प्रभूतं वेतनं, कथं तम् उद्योगं त्यजेयम् इति। अन्यत्र अवसरम् अप्राप्य अत्र आगमने कः विशेषः? अवसरे प्राप्ते अपि यः तं परित्यज्य आगच्छेत् सः एव योग्यः शिक्षः भवितुम् अर्हति। सन्न्यासित्वप्राप्तेः प्रथमलक्षणम् एतत्। वस्तुतत्त्वं ज्ञातवान् सः तरुणः उद्योगं निर्व्यामोहं परित्यज्य अनन्तरदिने एव आश्रमं प्रति आगतवान्।